श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरं लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांत रूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। उपज्मन्नुपवेत सेवातरनदीष्वा अग्ने पित्तमपामासि मण्डूकिताभिरागा हि सेमन्नो यज्ञं पावकवर्णग् शिवं कृधि अपामिदन्ययानग् समुद्रस्य निवेशनम् अन्याग्स्ते अस्मत्तावन्तु हेतयः पावको अस्मभ्यग् शिवो भाव अग्ने पावकरोचिषा मन्द्रया देव जिह्वया आदेवान्वक्षि यक्षि च स नः पावकदी दिवोऽग्ने देवां इहावः उपायज्ञग् हविश्च नः पावकया यश्चितयन्त्याकृपाक्षामन्रज उषसो न भानुना तूर्वन्नया मन्नेताशस्य नूरण आयो घृणेन तादृशाणो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिषे अन्याग्स्ते अस्मत्तावन्तु हेतयः पावको अस्मभ्यग् शिवो भाव वृषदेवेड्वरेहिषदेवेड्वानसदेवे स्वर्विदेवेट् ये देवा देवानां यज्ञियानाग् संवत्सरेणमुपभागमासाते अहुतादो हविषो यज्ञे अस्मिन् स्वयं पिबन्तु मधो नो घृतस्य ये देवा देवेष्वधि देवत्वमायन्ये ब्रह्मणः पुर एतारो अस्य येभ्यो नरते पवते धाम किञ्चन न ते दिवो न पृथिव्या अधिस्नुषु प्राणदा अपाणदा व्याणदा वर्चोदा वारिबोधाः अन्याग्स्ते अस्मत्तावन्तु हेतयः पावको अस्मभ्यग् शिवो भाव।